నారాయణీయం దశకం 93 బంధుస్నేహం విజహ్యాం తవ హి కరుణయా త్వయ్యుపావేశితాత్మా సర్వం త్యక్త్వా చరేయం సకలమపి జగద్వీక్ష మాయా విలాసం నానాత్వాద్భ్రాంతిజన్యాత్ సతి ఖలు గుణదోషావబోధే విధిర్వా వ్యాసేధో వా కథం తౌ त्वयि निहितमतेर्वीत वैषम्यबुद्धेः क्षुतृष्ठालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुष इह वरस्तज्ज निर्दुर्लभैव तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुर्यस्त्वयि न्यस्तचेताः तापोचित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः त्वत्कारुण्ये प्रवृत्ते कैव हि इव न हि गुरुर्लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिर्न हि चलति ततः सत्क्षमां शिक्षयेयम् गृह्णीयामि स तद्विषयपरिचयेऽप्यप्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशात् भातु निर्लेपता च स्वच्छस्यां पावनोऽहं मधुरगुदकवद्वह्निवन्मान् स्म गृह्णाम् सर्वान्नीनोऽपि दोषं तरुषु तामिव मां सर्वभूतेष्वेयां पुष्टिर्नष्टिः कलानां शशिन इव तनोर्नात्मनोऽस्तीति विद्यां तोयादिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात् स्नेहद्व्याधात्तपुत्र प्रणयमृतकपोतायितो मा स्म भुवम् प्राप्तं प्राश्नन् सहेय क्षुदमपि स्युवत् सिन्धुवत् श्यामगाधः मापप्तं मोषिदादौ सिकिनिशलभवत् भृङ्गवत्सारभागी भूयासं किन्तु तद्वत् धनचयनावसान्माहमीश प्रणेशम् मा बध्यासं तरुण्या गज इव वसया नार्जयेयं धनौघम् हर्तान्यस्तं हि माध्वी हर इव मृगवन्मामुहं ग्राम्यगीतैः नात्यासध्येयजो भोज्ये जश इव बडिसे पिङ्गळा वह्निरासः सुप्यां भर्तव्ययोगात् कुरर इव विभो स्वसामिषो न्यैर्न हन्यै वर्त्येयत्यक्तमानः स्वकमतिशिशुवन्निस्सहायच्चरेयं कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुद्ध्यै परमिषु कृदिव क्ष्मा मृदाया न कोशम् गेहेष्वन्यप्रणीतेष्वहीरविरिवा निवसान्युन्दुरोर्मन्दिरेषु त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदि त्यूर्णनाभात् प्रतीयां त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात् विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं दत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात् हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेमहेतोः गेहे वित्ते कलत्रादिषु च विवसितास्त्वत्पदं विस्मरन्ति सोऽयं वह्ने सुनो वा परमिह परतः साम्प्रतं चाक्षिकर्णत् वग्जिह्वाद्या विकर्षन्त्यव शमत इतः कोऽपि न त्वत्पदाब्जे दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं द्रढिष्ठां कुरु तव पदपङ्केरुहे पङ्कजाक्ष नूनं नाना भवान्ते समधिगत
మిమం ముక్తిదం విప్రదేహం క్షుద్రేహ హంత మామా క్షిప విషయరసే పాహి మాం మారుతేశ. సర్వం శ్రీకృష్ణార్పణమస్తు.